इकारान्तः नपुंसकलिङ्गः दधि शब्दः। इकारान्तः नपुंसकलिङ्गः दधि शब्दः। दधि दधि दधिनी दधिनी दधीनि। दधीनि। हे दधि हे दधि हे दधिनी हे दधिनी हे दधीनि। हे दधीनि। दधि दधि दधिनी दधिनी दधीनि। दधीनि। दध्ना दध्ना दधिभ्यां दधिभ्यां दधिभिः। दधिभिः। दध्ने दध्ने दधिभ्यां दधिभ्यां दधिभ्यः। दधिभ्यः। दध्नः दध्नः दधिभ्यां दधिभ्यां दधिभ्यः। दधिभ्यः। दध्नः दध्नः दध्नोः दध्नोः दध्नां दध्नां दध्नि दध्नि दध्नोः दध्नोः दधिषु। दधिषु। दधि दधिनी दधीनि। दधि दधिनी दधीनि। दधि दधिनी दधीनि। हे दधि हे दधिनी हे दधीनि। हे दधि हे दधिनी हे दधीनि। हे दधि हे दधिनी हे दधीनि। दधि दधिनी दधीनि। दधि दधिनी दधीनि। दधि दधिनी दधीनि। दध्ना दधिभ्यां दधिभिः। दध्ना दधिभ्यां दधिभिः। दध्ना दधिभ्यां दधिभिः। दध्ने दधिभ्यां दधिभ्यः। दध्ने दधिभ्यां दधिभ्यः। दध्ने दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्नः दध्नोः दध्नां दध्नः दध्नोः दध्नां। दध्नः दध्नोः दध्नां। दध्नि दध्नोः दधिषु। दध्नि दध्नोः दधिषु। दध्नि दध्नोः दधिषु। दधि दधिनी दधीनि। हे दधि हे दधिनी हे दधीनि। दधि दधिनी दधीनि। हे दधि हे दधिनी हे दधीनि। दधि दधिनी दधीनि। हे दधि हे दधिनी हे दधीनि। दधि दधिनी दधीनि। दध्ना दधिभ्यां दधिभिः। दधि दधिनी दधीनि। दध्ना दधिभ्यां दधिभिः। दधि दधिनी दधीनि। दध्ना दधिभ्यां दधिभिः। दध्ने दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्ने दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्ने दधिभ्यां दधिभ्यः। दध्नः दधिभ्यां दधिभ्यः। दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु। दध्नः दध्नोः दध्नां।
दध्नि दध्नोः दधिषु दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु दधि दधिनी दधीनि हे दधि हे दधिनी हे दधीनि दधि दधिनी दधीनि दधि दधिनी दधीनि हे दधि हे दधिनी हे दधीनि दधि दधिनी दधीनि दधि दधिनी दधीनि हे दधि हे दधिनी हे दधीनि दधि दधिनी दधीनि दध्ना दधिभ्यां दधिभिः दध्ने दधिभ्यां दधिभ्यः दध्नः दधिभ्यां दधिभ्यः दध्ना दधिभ्यां दधिभिः दध्ने दधिभ्यां दधिभ्यः दध्नः दधिभ्यां दधिभ्यः दध्ना दधिभ्यां दधिभिः दध्ने दधिभ्यां दधिभ्यः दध्नः दधिभ्यां दधिभ्यः दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु इकारान्तः नपुंसकलिङ्गः दधि शब्दः दधि दधिनी दधीनि हे दधि हे दधिनी हे दधीनि दधि दधिनी दधीनि दध्ना दधिभ्यां दधिभिः दध्ने दधिभ्यां दधिभ्यः दध्नः दधिभ्यां दधिभ्यः दध्नः दध्नोः दध्नां दध्नि दध्नोः दधिषु